गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरु विठ्ठलदास महाराज की जय। अथैकोनत्रिंशोऽध्यायः। श्रीशुक उवाच। भगवान् पिता रात्रिः शरदोत्फुल्लमल्लिकाः वीक्ष्य रन्तुं मनश्चक्रे योगमायामुपाश्रितः। दोडुराजः ककुभः करैर्मुखं प्राच्याविलिम्पन्नरुणेन शन्तमैः सचर्षणीनाम् उदगाच्युचो मृजन् प्रियः प्रियाया इव दीर्घदर्शनः। दृष्ट्वा कुमुद्वन्तमखण्डमण्डलं रमाणनाभं नवकुङ्कुमारुणं वनं च तत् कोमलगोभिरञ्जितं जगौकलं वामदृशां मनोहरम्। निशम्य गीतं तदनङ्गवर्धनं व्रजस्त्रियः कृष्णगृहीतमानसाः आजग्मुः अन्योन्यमलक्षितोद्यमाः। स यत्र कान्तो जवलोलकुण्डलाः दुहन्त्यः अभियुः काश्चित् दोहं हित्वा समुत्सुकाः। पयोधिश्रुत्य संयावम् अनुद्वास्यापराययुः परिवेशयन्त्यः तद्धित्वा पाययन्त्यः शिशून् पयः। शुश्रूषन्त्यः पतीन् काश्चित् अश्नन्त्यो अपास्य भोजनं लिम्पन्त्यः प्रमृजन्त्योऽन्या अञ्जन्त्यः काश्च लोचने। व्यत्यस्तवस्त्राभरणाः काश्चित् कृष्णान्तिकं ययुः ता वार्यमाणाः पतिभिः पितृभिः भ्रातृबन्धुभिः गोविन्दापहृतात्मानः नन्यवर्तन्त मोहिताः। अन्तर्गृहगताः काश्चित् गोप्यः अलब्धविनिर्गमाः कृष्णं तत् भावनायुक्ताः दध्युर्मीलितलोचनाः। दुःसहप्रेष्ठविरह तीव्रतापधुताशुभाः ध्यानप्राप्त अच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः तमेव परमात्मानं जारबुद्ध्यापि सङ्गताः। जहुः गुणमयं देहं सद्यः प्रक्षीणबन्धनाः। राजोवाच। कृष्णं विदुः परं कान्तं न तु ब्रह्मतया मुने गुणप्रवाहो परमः तासां गुणधियां कथम्। श्रीशुक उवाच। उक्तं पुरस्तादेतत्ते चैद्यः सिद्धिं यथागतः द्विषन्नपि हृषीकेशं किमुताधोक्षजप्रियाः। नृणां निःश्रेयसार्थाय व्यक्तिः भगवतो नृपः अव्ययस्य अप्रमेयस्य निर्गुणस्य गुणात्मनः। कामं क्रोधं भयं स्नेहम् ऐक्यं सौहृदमेव च नित्यं हरो विदधतः यान्ति तन्मयतां हि ते न चैवं विस्मयः कार्यः भवता भगवत्यजे योगेश्वरे
ईश्वरे कृष्णे यत एतद्विमुच्यते तादृष्ट्वान्तिकमायाताः भगवान् व्रजयोषितः अवदत् वदतां श्रेष्ठः वाचः पेशैः विमोहयन्। श्रीभगवानुवाच स्वागतं वो महाभागाः प्रियं किं करवाणि वः व्रजस्यानामयं कच्चित् ब्रूतागमनकारणम् रजन्येषा घोररूपा घोरसत्त्वनिषेविता प्रतियात व्रजं नेह स्थेयं स्त्रीभिः सुमध्यमाः मातरः पितरः पुत्राः भ्रातरः पतयश्च वः विचिन्वन्ति हि अपश्यन्तः मा कृध्वं बन्धुसाध्वसं दृष्टं वनं कुसुमितं राकेशकररञ्जितं यमुनानिललीलैजत् तरुपल्लवशोभितं तद्यातमाचिरं गोष्ठं शुश्रूषध्वं पतीन् सतीः क्रन्दन्ति वत्सा बालाश्च तान् पाययत द्रुह्यता अथवा मदभिस्नेहात् भवत्यो यन्त्रिताशयाः आगता हि उपपन्नं वः प्रीयन्ते मयि जन्तवः भर्तुः शुश्रूषणं स्त्रीणां परो धर्मो ह्यमायया तद्बन्धूनां च कल्याण्यः प्रजानां चानुपोषणम् दुःशीलो दुर्भगो वृद्धः जडो रोगी अधनोऽपि वा पतिस्त्रीभिः न हातव्यः लोकेप्सुभिः अपातकी अस्वर्ग्यम् अयशस्यं च फल्गुकृच्छ्रं भयावहं जुगुप्सितं च सर्वत्र औपपत्यं कुलस्त्रियाः श्रवणात् दर्शनात् ध्यानात् मयि भावोऽनुकीर्तनात् न तथा सन्निकर्षेण प्रतियात ततो गृहाण। श्रीशुक उवाच इति विप्रियमाकर्ण्य गोप्यो गोविन्दभाषितं विषण्णा भग्नसङ्कल्पाः चिन्तामापुः दुरत्ययाम् कृत्वा मुखान्यवशुच श्वसनेन शुष्यत् बिम्बाधराणि चरणेन भुवं लिखन्त्यः अस्त्रैरुपात्तमषिभिः कुचकुङ्कुमानि तस्थुर्मृजन्त्य उरुदुःखभरास्मतूष्णीम् प्रेष्ठं प्रियेतरमिव प्रतिभाषमानं कृष्णं तदर्थ विनिवर्तित सर्वकामाः नेत्रे विमृज्य रुदितोपहते स्म किञ्चित् सम्भ्रम्भगद्गदगिरो अब्रुवतानुरक्ताः गोप्यवूचुः मैवं विभोर्हति भवान् गतितुं नृशंसम् सन्त्यज्य सर्वविषयान् तव पादमूलौ भक्ता भजस्व दूरवग्रह मात्यजास्मान् देवो यथादिपुरुषः भजते मुमुक्षून् यत्पत्यपत्यसुहृदाम् अनुवृत्तिरङ्ग स्त्रीणां स्वधर्म इति
धर्मविदा त्वयोक्तौ अस्त्वेवमेतत् उपदेशपदे त्वयीशे प्रेष्टो भवान् तनुभृतां किल बन्धुरात्मा कुर्वन्ति हि त्वयि रतिं कुशलास्व आत्मन् नित्यप्रिये पतिसुतातिभिः आर्तिदैः क्यों तन्नः प्रसीदा परमेश्वरमास्म छिन्द्या आशाम्भृतां त्वयि चिरात् अरविन्दनेत्राः चित्तं सुखेन भवतापहृतं गृहेषु यन्निर्विशति उत करावपि गृह्यकृत्ये पादौ पदं न चलतः तव पादमूलात् यामः कथं व्रजमथो करवाम किं वा सिञ्चाङ्गनः त्वदधरामृत पूरकेण हासावलोक कलगीत जगृच्छयाग्न्यू नो चेद्वयं विरहजाग्नि उपयुक्तदेहाः ध्यानेन यामपदयोः पदवीं सखेते इर्ह्यम्बुजाक्ष तव पादतलं रमायाः दत्तक्षणं क्वचिदरण्य जनप्रियस्य अस्प्राक्ष्म तत्प्रभृति नान्यसमक्षमङ्ग स्थातुं त्वयाभिरमिता बत पारयामः श्रीर्यत्पदाम्बुजरजः चकमेतुलस्याः लब्ध्वापि वक्षसि पदं किल भृत्यजुष्टं यस्यास्ववीक्षणकृते अन्यसुरप्रयासः तद्वद्वयं च तव पादरजः प्रपन्नाः तन्नः प्रसीद वृजिनार्दनते अङ्घ्रिमूलौ प्राप्ता विसृज्य वसति त्वदुपास नाशाः त्वत्सुन्दर स्मितनिरीक्षण तीव्रकाम तप्तात्मनां पुरुषभूषणा देहि दास्यं वीक्ष्यालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधं हसितावलोकौ दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षश्रियैकरमणं च भवामदास्यः कास्त्र्यङ्गते कलपदायत मूर्छितेन सम्मोहितार्यचरितान् न चलेत् त्रिलोक्याः त्रैलोक्यसौभगमिदं च निरीक्ष्य रूपौ यद्गोद्विजद्रुममृगाः पुलकान्यबिभ्रन् व्यक्तं भवान् व्रजभयार्तिहरः अभिजातः देवो यथादिपुरुषः
सुरलोकगुप्ताः तन्नो निधेहि करपङ्कजम् आर्तबन्धो तप्तस्तनेषु च शिरस्सु च किङ्करीणाः। श्रीशुक उवाच इति विक्लवितं तासां श्रुत्वा योगेश्वरेश्वरः प्रहस्य सदयं गोपीः आत्मा रामोऽपि हरिरमत् ताभिः समेताभिरुदारचेष्टितः प्रियेक्षणोत्फुल्लमुखीभिः अच्युतः उदारहास द्विजकुन्ददीधितिः व्यरोचतैणाङ्क इवोडुभिर्वृतः उपगीयमान उद्गायन् वनिताशतयूथपः मालां बिभ्रद्वैजयन्तीं व्यचरन् मण्डयन् वनं नद्याः पुलिनमाविश्य गोपीभिः हिमवालुकम् रेमे तत्तरलानन्द कुमुदामोदवायुना बाहुप्रसारपरिरम्भ कराळकोरु नीवीस्तनालभननर्म नखाग्रपातैः क्ष्वेल्यावलोकहसितैः व्रजसुन्दरीणाम् उत्तम्भयन् रतिपतिं रमयाञ्चकार एवं भगवतः कृष्णात् लब्धमाना महात्मनः आत्मानं मेनिरे स्त्रीणां मानिन्यः अभ्यधिकं भुवि तासां तत्सौभगमदं वीक्ष्यमानं च केशवः प्रशमाय प्रसादाय तत्रैवान्तरधीयता। श्रीहरये नमः। श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे भगवतः रासक्रीडावर्णनं नाम 39. गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरु विठ्ठल दास महाराज की जय। अथ 30. श्रीशुक उवाच अन्तर्हिते भगवती सहसैव व्रजाङ्गणाः अतप्यन् तमचक्षाणाः करिण्य इव यूथपम् गत्यानुरागस्मितविभ्रमेक्षितैः मनोरमालाप विहारविभ्रमैः आक्षिप्तचित्ताः प्रमदारमापतेः तास्ता विचेष्टा जगृहुः तदात्मिकाः गतिस्मितप्रेक्षण भाषणादिषु प्रियाः प्रियस्य प्रतिरूढमूर्तयः असावहं त्वित्यबलास्तदात्मिकाः न्यवेदिषुः कृष्णविहार विभ्रमाः गायन्त्य उच्चैः अमुमेव संहताः विचिक्युः उन्मत्तकवद्वनाद्वनम् पप्रच्छुः आकाशवदन्तरं बहिः भूतेषु सन्तं पुरुषं वनस्पतीन् दृष्टो वः कच्चिदश्वत्था प्लक्षन्यग्रोधनो मनः नन्दसूनुर्गतो हृत्वा प्रेमहासावलोकनैः कच्चित् कुरबकाशोक नागपुन्नागचम्पकाः रामानुजः मानिनीनाम् इतो दर्पहरस्मितः कच्चित् तुलसी कल्याणि गोविन्दचरणप्रिये
सहत्वा अलिकुलैर्बिभ्रत् दृष्टस्ते अतिप्रियोच्युतः मालत्यदर्शिवः कश्चित् मल्लिके जातियूथिके प्रीतिं वो जनयन् यातः करस्पर्शेन माधवः चूतप्रियालपनसासनकोविदार जंवर्कबिल्वबकुलाम्र कदम्बनीपाः येऽन्ये परार्थभवकाः यमुनोपकूलाः शंसन्तु कृष्णपदवीं रहितात्मनाम्नः किं ते कृतं क्षितितपो बत केशवाङ्घ्रि स्पर्शोत्सवः उत्पुलकिताङ्गरुहैः विभासि अप्यङ्घ्रि सम्भव उरुक्रमविक्रमाद्वा आहो वराहवपुषः परिरम्भणेन अप्येन पत्न्युपगतः प्रिययेह गात्रैः तन्वन्दृशां सखिसु निर्वृतिमच्युतो वः कान्ताङ्गसङ्ग कुचकुङ्कुमरञ्जितायाः कुन्दस्रजः कुलपतिरिघवाति गन्धः बाहुं प्रियां स उपधाय गृहीतपद्मः रामानुजः तुलसीकालिकुलैः मदान्धैः अन्वीयमान इगवस्तरवः प्रणामं किं वाभिनन्दति चरन् प्रणयावलोकैः पृच्छते मालता बाहून् अप्यासृष्टा वनस्पतेः नूनं कत्करजस्पृष्टाः बिभ्रति उत्पुलकान्यगो इति उन्मत्तवचो गोप्यः कृष्णान्वेषणकातराः लीला भगवतस्तास्ताः ह्यनुचक्रुः तदात्मिकाः कस्याश्चित् पूतनायन्त्याः कृष्णायन्ती अपिबत् स्तनं तोकायित्वा रुदत्यन्या पदाहञ्छकटायतीं दैत्यायित्वा जहारान्याम् एका कृष्णार्भभावनां रिङ्गयामास काप्यङ्घ्री कर्षन्ती घोषनिस्वनैः कृष्णरामायिते द्वे तु गोपायन्त्यश्च काश्चन वत्सायतीं हन्ति चान्या तत्रैका तु बकायतीम् आहूय दूरगायद्वत् कृष्णस्तमनुकुर्वतीं वेणुं क्वणन्तीं क्रीडन्तीम् अन्याः शंसन्ति साध्विति कस्याञ्चित् स्वभुजं न्यस्य चलन्त्याः पराननु कृष्णोऽहं पश्यत गतिं ललितामिति तन्मनाः माभैष्ट वातवर्षाभ्यां तत्राणं विहितं मया इत्युक्त्वा एकेन हस्तेन यतन्ती उन्निदधे अम्बरम् आरुह्यैकापदाक्रम्य शिरस्याः परां नृपा दुष्टाहे गच्छ जातोऽहं खलानां ननु दण्डधृक् तत्रैकोवाच हे गोपाः दावाग्निं पश्यतोल्बणं चक्षूंषि आश्वपिदध्वं वः विधास्ये क्षेममञ्जसा बद्धान्यया स्रजा काचित् तन्वी तत्र उलूखले भीता सुदृक्पिधायास्यं
भेजे भीतिविडम्बनम् एवं कृष्णं पृच्छमानाः बृन्दावनलतास्तरून् व्यचक्षतवनोद्देशे पदानि परमात्मनः पदानि व्यक्तमेतानि नन्दसूनोः महात्मनः लक्ष्यन्ते हि ध्वजाम्भोज वज्राङ्कुशयवादिभिः तैस्तैः पदैः तत्पदवीम् अन्विच्छन्त्यो अग्रतो अबलाः वध्वा पदैः सुपृक्तानि विलोक्यार्ताः समब्रुवन् कस्याः पदानि चैतानि यातायानन्दसूनुना असन्न्यस्तप्रकोष्ठायाः करेणोः करिणा यथा अनया आराधितो नूनं भगवान् हरिरीश्वरः यन्नो विहाय गोविन्दः प्रीतो याम् अनयद्रहः धन्या अहो अमी आल्यः गोविन्दाङ्घ्रि अब्जरेणवः यान् ब्रह्मेशो रमादेवी दधुः मूर्ध्नि अघनुत्तये तस्या अमूनिनः क्षोभं कुर्वन्त्युच्चैः पदानि यत् यैकापहृत्य गोपीनां रहो भुङ्क्ते अच्युताधरं न लक्ष्यन्ते पदान्यत्र तस्यानूनं तृणाङ्कुरैः खिद्यत् सुजाताङ्घ्रितलाम् उन्निन्ये प्रेयसीं प्रियाः इमानि अधिकमग्नानि पदानि वहतो वधूं गोप्यः पश्यत कृष्णस्य भाराक्रान्तस्य कामिनः अत्रावरोपिता कान्ता पुष्पहेतोः महात्मना अत्र प्रसूनावचयः प्रियार्थे प्रेयसा कृतः प्रपदाक्रमणे येते पश्यता सकले पदे केशप्रसाधनं त्वत्र कामिन्याः कामिना कृतं तानि चूडयता कान्ताम् उपविष्टमिह ध्रुवम् रेमेतया चात्मरत आत्मा रामोऽपि अखण्डितः कामिनां दर्शयन् दैन्यं स्त्रीणां चैव दुरात्मताम् इत्येवं दर्शयन्त्यस्ताः चेरुर्गोप्यो विचेतसः यां गोपीम् अनयत्कृष्णः विहायान्याः स्त्रियो वने सा च मेने तदात्मानं वरिष्ठं सर्वयोषितां हित्वा गोपीः कामयाणाः मामसौ भजते प्रियः ततो गत्वा वनोद्देशं दृप्ता केशवमब्रवीत् न पारयेऽहं चलितुं नय मां यत्र ते मनः एवमुक्तः प्रियामाह स्कन्ध आरुह्यतामिति ततश्च अन्तर्दधे कृष्णः सावधूः अन्वतप्यता हा नाथ रमणप्रेष्ठा क्वासि क्वासि महाभुजा दास्यास्ते कृपणाया मे सखे दर्शय सन्निधिम् अन्विच्छन्त्यो भगवतो मार्गं गोप्यो अविदूरतः ददृशुः प्रियविश्लेष
मोहितां दुःखितां सखीं तया कथितमाकर्ण्य मानप्राप्तिं च माधवात् अवमानं च दौरात्म्यात् विस्मयं परमं ययोः ततो विशन् वनं चन्द्रज्योत्स्ना यावत् विभाव्यते तमः प्रविष्टमालक्ष्य ततः निववृतुस्त्रियः तन्मनस्काः तदालापाः तद्विचेष्टाः तदात्मिकाः तद्गुणानेव गायन्त्यः नात्मागाराणि सस्मरुः पुनः पुलिनमागत्य कलिन्द्याः कृष्णभावनाः समवेताः जगुः कृष्णं तदागमन काङ्क्षिताः श्रीहरये नमः श्रीहरये नमः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां कृष्णान्वेषणं नाम 30 गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरु विठ्ठलदास महाराज की जय। अथैकत्रिंशोऽध्यायः गोप्यवोचुः जयति तेऽधिकं कृष्णा जन्मना व्रजः श्रयत इन्दिरा कृष्णा शश्वदत्रहि दयितदृश्यतां कृष्णा दिक्षु तावकाः त्वयि धृता सवः कृष्णा त्वां विचिन्वते शरदुदाशये कृष्णा साधुजात सत्सरसिजोदर कृष्णा श्रीमुषादृशा सुरतनाथ ते कृष्णा अशुल्कदासिकाः वरद निघ्नतो कृष्णा नेह किं वधः विषजलाप्ययात् कृष्णा म्यालराक्षसात् वर्षमारुतात् कृष्णा वैद्युतानलात् वृषमयात्मजात् कृष्णा विश्वतो भयात् ऋषभते वयं कृष्णा रक्षितामुः न खलु गोपिका कृष्णानन्दनो भवान् अखिलदेहिनां कृष्णा अन्तरात्मदृक् विखनसार्थितो कृष्णा विश्वगुप्तये सखवु देवान् कृष्णा सात्वतां कुले विरचिता भयं कृष्णा वृष्णिधुर्यते चरणमीयुषां कृष्णा संसृतेर्भयात् करसरोरुहं कृष्णा कान्तकामदं शिरसि देहिनः कृष्णा श्रीकरग्रहम् व्रजजनार्तिहं कृष्णा वीरयोषितां निजजनस्मय कृष्णा ध्वंसनस्मिता भज सखे भवत्कृष्णा किं करीस्मनो जलरुहाननं कृष्णा चारुदर्शय प्रणतदेहिनां कृष्णा पापकर्शनं तृणचरानुगं कृष्णा श्रीनिकेतनं फनिफनार्पितं कृष्णा ते पदाम्बुजं
कृणुकुचेषु नः कृष्णा कृन्धिहृच्छयम् मधुरया गिरा कृष्णा वल्गुवाक्यया बुधमनोज्ञया कृष्णा पुष्करीक्षणा विधिकरीरिमा कृष्णा वीरमुह्यतीः अधरसीधुना आप्याययस्व नः तव कथामृतं कृष्णा तप्तजीवनम् कविभिरीडितो कृष्णा कल्मषापहम् श्रवणमङ्गलं कृष्णा श्रीमदाततो भुवि गृह्णन्ति ते कृष्णा भूरिदा जनाः प्रहसितं प्रिय कृष्णा प्रेमवीक्षणं विहरणं च ते कृष्णा ध्यानमङ्गलम् रहसि संविदो कृष्णा या हृदि स्पृशः कुहकनो मनः कृष्णा क्षोभयन्ति चलसि यद्व्रजात् कृष्णा चारयन् पशून् नളിनसुन्दरौ कृष्णा नाचते पदम् शिलतृणाङ्कुरैः कृष्णा सीदतीति नः कलिलतां मनः कृष्णा कान्ता गच्छति दिनपरीक्षये कृष्णा नीलकुन्तलैः वनरुहाननं कृष्णा बिभ्रदावृतं घनरजस्वलं कृष्णा दर्शयन्मुहुः मनसि न स्मरं कृष्णा वीरयच्छसि प्रणतकामदं कृष्णा पद्मजार्चितं धरणिमण्डनं कृष्णा ध्येयमापदि चरणपङ्कजं कृष्णा शन्तमं च ते रमणनस्तनेषु कृष्णा अर्पयाधिः सुरतवर्धनं कृष्णा शोकनाशनं स्वरितवेणुना कृष्णा सुष्ठुचुम्बितम् इतरराग विस्मारणं नृणां वितरवीरनः कृष्णा ते धरामृतम् अटति यद्भवान् कृष्णा अह्निकाननं त्रुटिर्युगायते कृष्णा त्वामपश्यताम् कुटिलकुन्तलं कृष्णा श्रीमुखं च ते जडबुदीक्षतां कृष्णा पक्ष्मकृदृशाम् पतिसुतान्वय कृष्णा भ्रातृबान्धवान् अतिविलङ्घ्यते अन्त्यच्युतागताः गतिविदस्तव उद्गीतमोहिताः कितवयोषितः कृष्णा कस्त्यजिन्निशि रहसि संविदं कृष्णा हृच्छयोदयं प्रहसिताननं कृष्णा प्रेमवीक्षणम् बृहदुरश्रियो कृष्णा वीक्ष्य धामते मुहुरतिस्पृहा कृष्णा मुह्यते मनः व्रजवनूकसां कृष्णा व्यक्तिरङ्गते वृजिनहन्त्र्यलं कृष्णा विश्वमङ्गलं त्यजमनाक्षनः
कृष्णा त्वत्स्पृहात्मनां स्वजनहृद्रजां कृष्णा इन्निषूदनम् यत्ते सुजात चरणाम्बुरुहं स्तनेषु भीताशनैः प्रियदधीमहि कर्कशेषु तेनाटवीम् अटसि तथेन किं स्वित् कुर्पादिभिः भ्रमति धीः भवदायुषां नगा श्रीहरये नमः श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नाम 31 गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरु विठ्ठलदास महाराज की जय। अथ 32 श्रीशुक उवाच इति गोप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसाः तासाम् आविर्भूत शौरिः स्मयमानमुखम्बुजः पीताम्बरधरस्रग्वी साक्षान् मन्मथः तं विलोक्यागतं प्रेष्ठं प्रीत्युत्फुल्लदृशो बलाः उत्तस्थुः युगपत्सर्वाः तन्वः प्राणमिवागतं काचित् कराम्बुजं शौरेः जगृहे अञ्जलिनामुदा काचिद्दधार तद्बाहुम् अंसे चन्दनरूषितं काचिदञ्जलिना गृह्णात् तन्वीताम्बूलचर्वितम् एका तदङ्घ्रिकमलं सन्तप्ता स्तनयोरधात् एका भृगुटिम् आबध्य प्रेमसंरम्भविह्वला घ्नतीवैक्षत् कटाक्षेपैः सन्दष्टदशनच्छदा अपरा निमिषदृग्भ्यां जुषाणा तन्मुखाम्बुजम् आपीतमपि नातृप्यत् सन्तः तच्चरणं यथा तं काचित् नेत्ररन्ध्रेण हृदि कृत्य निमील्य च पुलकाङ्ग्युपगुह्यास्ते योगीवानन्दसम्प्लुता सर्वास्ताः केशवालोक परमोत्सवनिर्वृताः जहुः विरहजं तापं प्राज्ञं प्राप्य यथा जनाः ताभिर्विधूतशोकाभिः भगवान् अच्युतो वृतः व्यरोचताधिकं तात पुरुषः शक्तिभिर्यथा ताः समादाय कालिन्द्या निर्विश्य पुलिनं विभुः विकसत् कुन्दमन्दार सुरभ्यनिलषट्पदं शरच्चन्द्रांशुसन्दोह ध्वस्तदोषातमः शिवम्
कृष्णाया हस्ततरला चितकोमलवालुकं तद्दर्शनाह्लाद विधूतहृद्रुजः मनोरथान्तं श्रुतयो यथाययुः स्वैरुत्तरीयैः कुचकुङ्कुमाङ्कितैः अचीक्लपन्नासनम् आत्मबन्धवे तत्रोपविष्टो भगवान् स ईश्वरः योगेश्वरान्तः हृदि कल्पितासनः चकास गोपी परिषद्गतोर्चितः त्रैलोक्यलक्ष्म्येकपदं वपुर्दधत् सभाजयित्वा तमनङ्गदीपनं सहासलीलेक्षण विभ्रमभ्रुवा संस्पर्शनेन अङ्ककृताङ्घ्रिहस्तयोः संस्तुत्यैषत् कुपिता बभाषिरे गोप्यवूचुः भजतो अनुभजन्त्येक एतद्विपर्ययम् नो भयांश्च भजन्त्येक एतन्नो ब्रूहि साधु भोः। श्रीभगवानुवाच मिथो भजन्ति ये सख्यः स्वार्थैकान्तोद्यमाहिते न तत्र सौहृदं धर्मः स्वार्थार्थं तद्धि नान्यथा भजन्ति अभजतो ये वै करुणाः पितरो यथा धर्मो निरपवादोऽत्र सौहृदं च सुमध्यमाः भजतोऽपि न वै केचित् भजन्ति अभजतः कुतः आत्मारामा हि आप्तकामाः अकृतज्ञा गुरुद्रुहः नाहं तु सख्यो भजतोऽपि जन्तून् भजाम्यमीषाम् अनुवृत्तिवृत्तये यथा धनो लब्धधने विनष्टे तच्चिन्तयान्यन्निभृतो न वेद एवं मदर्थोज्झित लोकवेद स्वानां हि वो मय्यनुवृत्तये अबलाः मया परोक्षं भजतातिरोहितं मासूयितुं मार्हथ तत्प्रियं प्रियाः न पारयेऽहं निरवद्य संयुजां स्वसाधुकृत्यं विबुधायुषापि वः यामा भजन् दुर्जरगेहशृङ्खलाः संवृश्च्य तद्वः प्रतियातु साधुना। श्रीहरये नमः। श्रीहरये नमः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीसान्त्वनं नाम 32 गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरु विठ्ठलदास महाराज की जय। अथ 33 श्रीशुक उवाच इत्थं भगवतो गोप्यः श्रुत्वा वाचः सुपेशलाः जहुः विरहजं तापं तदङ्कोपचिताशिषः तत्रारभत गोविन्दः रासक्रीडाम् अनुव्रतैः स्त्रीरत्नैः अन्वितः प्रीतैः अन्योन्या बद्धबाहुभिः रासोत्सवः सम्प्रवृत्तः गोपीमण्डलमण्डितः
योगेश्वरेण कृष्णेन तासां मध्ये द्वयोर्द्वयोः प्रविष्टेन गृहीतानां कण्ठे स्वनिकटं स्त्रियः यं मन्येरन् नभस्तावत् विमानशतसङ्कुलं दिवौकसां सदाराणाम् औत्सुक्य अपहृतात्मनां ततो दुन्दुभयो नेदुः निपेतुः पुष्पवृष्टयः जगुः गन्धर्वपतयः सस्त्रीकाः तद्यशोमलं वलयानां नूपुराणां किङ्किणीनां च योषितां सप्रियानामभूत् शब्दः तुमुलो रासमण्डले तत्राति शुशुभेताभिः भगवान् देवकीसुतः मध्ये मणीनां हैमानां महामारकतो यथा पदन्यासैः भुजविधुतिभिः सस्मितैः भ्रूविलासैः भज्यन्मध्यैः चलकुचपटैः कुण्डलैः गण्डलोलैः स्विद्यन्मुख्यः कबररशनाग्रन्थयः कृष्णवध्वः गायन्त्यस्तं तडित इव तामेघचक्रे विरेजुः उच्चैः जगुः नृत्यमानाः रक्तकण्ठ्यो रतिप्रियाः कृष्णाभिमर्शमुदिताः यद्गीतेन इदमावृतं काचित् समं मुकुन्देन स्वरजातीरमिश्रिताः उन्निन्ये पूजिता तेन प्रीयता साधु साध्विति तदेव ध्रुवम् उन्निन्ये तस्यै मानं च बह्वदात् काचित् रासपरिश्रान्ता पार्श्वस्थस्य गदाभृतः जग्राह बाहुना स्कन्धं श्लथद्वलयमल्लिका तत्रैकां सगतं बाहुं कृष्णस्योत्पलसौरभं चन्दनालिप्तम् आघ्राय हृष्टरोमा चुचुम्बः कस्याश्चित् नाट्यविक्षिप्त कुण्डलं त्रिषमण्डितं गण्डं गण्डे सन्दधत्या अदात् ताम्बूलचर्वितं नृत्यन्ती गायती काचित् कूजन्नूपुरमेखला पार्श्वस्थ अच्युतहस्ताब्जं श्रान्ताधात् स्तनयोः शिवं गोप्यः लब्ध्वा अच्युतं कान्तं श्रिययेकान्तवल्लभं गृहीतकण्ठ्यः तद्दोर्भ्यां गायन्त्यस्तं विजह्रिरे कर्णोत्पलालकविटङ्ककपोलघर्म वक्त्रश्रियो वलयनूपुरघोषवाद्यैः गोप्यः समं भगवता न नृतुस्वकेशस्त्रस्त्रस्त्रजाः भ्रमरगायक रासगोष्ठ्याम् एवं परिष्वङ्ग कराभिमर्श स्निग्धे क्षणोद्दाम विलासहासैः रेमे रमेशो व्रजसुन्दरीभिः यथार्भकः स्वप्नदर्शनैः
प्रतिबिम्बविभ्रमः तदङ्गसङ्गप्रमुदा कुलेन्द्रियाः केशान्दुकूलं कुचपट्टिकां वा नाञ्जः पृथिव्योढुमलं व्रजस्त्रियः विस्रस्तमालाभरणाः उरूद्वः कृष्णविक्रीडितं वीक्ष्य मुमुहुः खेचरस्त्रियः कामार्दिताः शशाङ्कश्च सगणो विस्मितो अभवत् कृत्वा तावन्तम् आत्मानं यावतीः गोपयोषितः रेमे स भगवान्स्ताभिः आत्मा रामोऽपि लीलया तासाम् अतिविहारेण श्रान्तानां वदनानि सः प्रामृजत् करुणः प्रेम्णा शन्तमेनाङ्गपाणिना गोप्यस्फुरत् पुरटकुण्डलकुन्तलत्विड् गण्डश्रिया सुधितहासनिरीक्षणेन मानं दधत्य ऋषभस्य जगुः कृतानि पुण्यानि तत्कररुह स्पर्शप्रमोदाः ताभिः युतः श्रममपोहितुमङ्गसङ्ग घृष्टस्रजः सकुचकुङ्कुमरञ्जितायाः गन्धर्वपालिभिः अनुद्रुत आविशद्वाः श्रान्तो गजीभिः इभराडिव भिन्नसेतुः सोम्भस्यलं युवतिभिः परिषिच्यमानः प्रेम्णेक्षितः प्रहसतिभिः इतस्ततोऽङ्ग वैमानिकैः कुसुमवर्षिभिरीड्यमानो रेमे स्वयं स्वरतिरत्र गजेन्द्रलीलः ततश्च कृष्णोपवने जलस्थल प्रसूनगन्धानिलजुष्टदिक्तटे चचारभृङ्ग प्रमदागणावृतः यथा मदच्युत द्विरदः करेणुभिः एवं शशाङ्काशु विराजिता निशाः ससत्यकामो अनुरता बलागणः शिषेव आत्मनि अवरुद्धसौरतः सर्वाः शरत्काव्यकथारसाश्रयाः राजोवाच संस्थापनाय धर्मस्य प्रशमायेतरस्य च अवतीर्णो हि भगवान् अंशेन जगदीश्वरः स कथं धर्मसेतूनां वर्ताकर्ताभिरक्षिता प्रतीपम् आचरद्ब्रह्मन् परदाराभिमर्शनम् आप्तकामो यदुपतिः कृतवान् वै जुगुप्सितं किम् अभिप्राययेतं नः संशयं छिन्धि सुव्रता श्रीशुक उवाच धर्मव्यतिक्रमो दृष्टः ईश्वराणां च साहसं तेजीयसां न दोषाय वह्नेः सर्वभुजो यथा नैतत् समाचरेत् जातु मनसापि ह्यनीश्वरः विनश्यति आचरन्मौढ्यात् यथा रुद्रो अब्धिजं विषम् ईश्वराणां वचः सत्यं तथैव
आचरितं क्वचित् तेषां यत् स्ववचो युक्तं बुद्धिमान् तत्समाचरेत् कुशलाचरितेनैषाम् इह स्वार्थो न विद्यते विपर्ययेण वानर्थो निरहङ्कारिणां प्रभो किमुताखिलसत्त्वानां तिर्यङ्मर्त्यदिवौकसाम् ईशितुश्चेशितौ यानां कुशलाकुशलान्वयः यत्पादपङ्कजपराग निषेवतृप्ताः योगप्रभावविधुत अखिलकर्मबन्धाः स्वैरं चरन्ति मुनयोऽपि न नह्यमानाः तस्येच्छया आत्तवपुषः कुत एव बन्धः गोपीनां तत्पतीनां च सर्वेषामेव देहिनां योऽन्तश्चरति सोऽध्यक्षः क्रीडनेनेकदेहभाक् अनुग्रहाय भूतानां मानुषं देहम् आस्थितः भजते तादृशीः क्रीडाः याः श्रुत्वा तत्परो भवेत् नासूयन् खलु कृष्णाय मोहितास्तस्य मायया मन्यमानाः स्वपार्श्वस्थान् स्वान् स्वान् दारान् व्रजौकसः ब्रह्मरात्र उपावृत्ते वासुदेवानुमोदिताः अनिच्छन्त्यो ययुर्गोप्यः स्वगृहान् भगवत्प्रियाः विक्रीडितं व्रजवधूभिरिदं च विष्णोः श्रद्धान्वितो नु शृणुयात् अथ वर्णयेद्यः भक्तिं परां भगवती प्रतिलभ्य कामं हृद्रोगम् आशु अपहिनोति अचिरेण धीरः। श्रीहरये नमः। श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वादेरासक्रीडावर्णनं नाम त्रयस्त्रिंशोऽध्यायः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरु विठ्ठलदास महाराज की जय।